377 श्लोकः पूर्वस्मिन् श्लोके किमुक्तम् अत्र पुरातनानां विपुरन्दराणां प्रशासितारोऽपि दिशासु भूपाः पुरं तदेतत् पुरन्दरं पादौ अन्ताभ्युपेत्याप्यलमर्थयन्ति तत्र विद्यमानाः पुरातनं तत्र पुरातनम् इत्युक्ते अतीव चिरन्तनं बहुकालिक पुरान्तराणाम् अन्यनगरेषु विद्यमानानां प्रशासितारः राज्ञः अपि भूपाः पुरं तदेतत् अपुरन्तमादौ आदौ नाम युद्धे तावत् स्वशरीरम् अस्मिन्नेव पुरे अर्थितुं नाम मरणं प्राप्तुम् इच्छन्ति युद्धे मरणमपि भवतु इदमेव पुरम् अस्माकम् उन्नतम् अस्ति इति तेषां देशाभिमानः अत्र वर्णितः कृशाणुः निरूपणम् अभिनीय सास्वरसम् निरूपणम् अभिनीय नाम सास्वरसम् इत्युक्ते अस्वरसेन नाम असन्तोषेण सहितं तत् वदति किम् अन्त चिरन्तनानाम् इदानीन्तनानां च वसुन्धरा धुरन्धराणाम् अवारणीयो असौ अविवेकः स्वामी चिरन्तनः नाम पुरातनः पुरातनानाम् इदानीन्तनानाम् उभयत्र तावत् वसुन्धरायाः धुरन्धराणां वसुन्धरा धुरन्धराः इत्युक्ते राजानः तेषाम् अवारणीयः असौ अविवेकः वारयितुम् अशक्यः अविवेकः वर्तते நம்ம இந்த ஊர்ல இருக்கிறவாளுக்கு ராஜாக்களுக்கு ஒரு தடுக்க முடியாததான ஒரு அவிவேகம் இருக்கு என்ன ராஜ்யே கந்ததனே சித பின்றுவரோ ராஜ்யே சத்யூர்ஜிதே 377 राज्ये हन्तधनुधिते बिन्ध्रुवरो राज्ये सत्यूर्जिते संभोगानुगुणा विलोचन गुणैः अम्बोजदम्बद्रुहः कल्याणी तरुणीरुपेक्ष करुणाहीनः ससेनः स्वयं अर्तुरुशत्रुधरां चिराधभिलषन् मर्तुं रणे जृम्भते स्वामिन् अत्र विद्यमानाः कथं सन्ति इत्युक्ते प्राज्यं नाम अत्यधिकं धने स्थितेपि धनम् अस्ति चेदपि एवं राज्येपि सद्यूर्जिते राज्यादि ऊर्जितं धनादि सम्पन्नं राज्येनापि अस्ति इति च नाम संभोगानुगुणाः संभोगः नाम तस्य अनुभवः तस्य अनुभवयोग्यत्वम् अनुरूपाः सुरतयोग्याः देवलोकयोग्याः विलोचन गुणैः अम्बोज दम्बद्रुहः विलोचनं नाम नेत्रं नेत्रयोः विशालत्वम् अतीव शोभमानत्वम् अस्ति कथम् अम्बोज दम्बद्रुहः अम्बोजम् इत्युक्ते कमलम् इत्यर्थः कमलानां दम्भः तत्र गर्वविनाशयिता नाम कमलस्य सौन्दर्यादपि अतीव सौन्दर्यवन्तः ये कल्याणी तरुणीमुपेक्ष्य कल्याणगुणयुक्ताः तरुणी स्त्रियः तान् उपेक्ष्य करुणाहीनः ससेन स्वयं करुणाहीनः दयाहीनः राजा किं करोति शत्रुधरां शत्रोः धरां पृथिवीं चिरादभिलषन् बहुकालं यावत् अपहर्तुं वाञ्छति सन् ससेनः सेनया सह रणे स्वयं रणे प्राणान् त्यक्तुं जृम्भते नाम सारः कः इत्युक्ते बहुधनमस्ति सर्वम् उन्नतं गृहमस्ति सौन्दर्ययुक्त लावण्ययुक्त स्त्रियः वर्तन्ते तरुणी स्त्रियः वर्तन्ते तान् सर्वान् स्वराज्यं सर्वमुपेक्ष्य
परराज्य अभिलाषकरणे अविवेकः वर्तते। तत्र लोके उच्यते खलु तमिळ् इलक्कीय वरलार् मध्ये चोळराजानः एव अधिकं देशं रक्षितवन्तः इति। अतः तेषां तावत् देशेषां परदेशानाम् आक्रमणे नाम परदेशानां परशत्रूणां विजयं प्राप्य आक्रमणं तेषाम् इष्टम् इति कृशानुः तेषां विषये कष्टं वदति। அந்த தேசத்தில் இருக்கக்கூடியதான ராஜாக்களுக்கு செல்வங்கள், ராஜ்யம், அழகான கண்களை உடையதான கமலத்தையும் தாமரையையும் கர்வப்படக்கூடியதான அழகான கண்களை உடையதான பெண்கள்ல இருந்தாலும் அவளை விட்டுட்டு தய இல்லாம எதிருடைய பூமியை அடிக்கணும், அவளை இது பண்ணி அந்த ராஜ்யத்தை அடையணும்னு நினைக்கிறா. அப்படி அந்த சண்டை போட்டு தன்னுடைய பிராணனை விடுற அளவுக்கு இருக்கா அந்த அந்த தஞ்சாவூர் தேசத்து ராஜாக்கள்னு சொல்றோம். விஸ்வாவசு விருத்த புத்தே विरुद्ध बुद्धे नम विरुद्ध युक्तायुक्त विवेकरहितः भवान् अस्ति। कथम् इत्युक्ते तावद् अविवेकम् आकलयसि नाम अविवेकतया भवान् कथयति इति कृशाणुं विश्वावसुः कथयति। मैडम पद्ममालिनी मैडम तंजावुरी तंजावुरी वर्णनम 378வது श्लोकम। ओके। संपद्वन्य सरिज्जरी सहजरी संपासमं प्राभवं नार्य सूर्य करावलीड रजनी छायासु सुद्यौवनाः देह स्नेह विहीन दीपसक इत्यालोच्य पृथ्वीश्वराः प्राणान् जुह्वति नाकमाकलयितुं शुद्धा हि युद्धानले। स्वामिन् अत्र विद्यमानाः कथं सन्ति इत्युक्ते हि शुद्धाः पृथ्वीश्वराः। शुद्धाः नाम शास्त्रे यत् विहितं तेन अनुसारेण निर्मल अंतःकरणाः वर्तन्ते राजानः। शास्त्रे यत् विहितं तदनुसारेण निर्मल अंतःकरण बुद्ध्या वर्तमानाः राजानः ते तावत् संपद्वन्य सरिज्जरी सगजरी 378 श्लोकम मैडम मैडम वन्य सरिज्जरी सगजरी संपत्ति। वन्यम नाम वने भवाः वन्याः वनं वने विद्यमान अरण्ये विद्यमानौ सरिद् नद्याः नद्याः जरी नाम प्रवाहः नाम वर्षाकालौ उत्पन्न वने विद्यमान सरित् प्रवाहः तत् सहचरी संपत् नाम तेषां धनम् अत्यधिकं वर्तते इति एवम् एकः अर्थः। अनन्तरं किमस्ति प्राभवं संपासमं प्रभोः भावः प्राभवं प्रभुत्वं तद् संपत् नाम विद्युत् नाम तडित् सौदा मणि विद्युत् नाम प्रभुत्वं नाम प्रभुत्वं तावत् तडित् सदृशं। तडित् कथं वर्तते किञ्चित् क्षणं तिष्ठति किञ्चित् क्षणम् आगच्छति तडित् सौदा मणि क्षणस्थायि विद्युत्वत्। तदेव एकं पद्यमस्ति अस्माकं गुरवः कथयन्ति किम् इत्युक्ते यौवनं धनसम्पत्तिः प्रभुत्वम् अविवेकिता एकैकमप्यनर्थाय किमु यत्र चतुष्टयम्। एकस्य सकाशे यौवनं वर्तते प्रभुत्वं सः एव राजा नाम उन्नतः नेता इत्यादि बुद्धिः। अविवेकः विवेक ज्ञानशून्यत्वं युक्तायुक्त विवेक ज्ञानरहितः अविवेकिता प्रभुत्वम् अविवेकिता यौवनं धनसम्पत्ति अधिकं धनम् अस्ति तर्हि किं भवति एकमस्ति चेदेव सः अतीव क्रूर बुद्धिमान् भवितुमर्हति। चत्वारः भवन्ति चेत् किं नाम एतत् सर्वं क्षणस्थायी भवन्ति क्षणिकानि भवन्ति। प्राभवं संपासमं संपा इत्युक्ते
तडित् इत्यर्थः। अस्तु नार्यः नार्यः नाम स्त्रियः सूर्यकरावलीड रजनी छाया सुहृद्यौवनाः सूर्यस्य किरणैः व्याप्ताः तत्प्रसारपर्यन्तस्थायिन्यः स्त्रियः रजन्याः रात्रे छाया मित्रभूतमिति नाम यौवनं तावत् तेषां तदा वर्तते केषां नारी स्त्रीणां वर्तते सूर्योदयपर्यन्तस्थायी रजनीवत् स्वल्पकालपर्यन्तस्थायित्वं तरुण्यं तारुण्यं तरुणावस्था तत्र शङ्करभगवत्पादाः वदन्ति खलु तरुणस्तावतु तरुणीरक्तः चिन्ता परे ब्रह्मणि कोऽपि न सक्तः इति एकत्र भजगोविन्दस्तुतो वदति। अतः धनं तावत् विद्युत्वत् क्षणस्थायी तारुण्यं तावत् सूर्योदय कालादारभ्य रात्रिपर्यन्त रूप किञ्चित् कालावस्थाय भवति। अस्तु देहः स्नेहविहीन दीपशिख यदा तैलं विना स्नेहविहीनं तैलरहितं दीपः यदा वर्तते तद्वत् कालः अनश्वरः वर्तते कालः अतीव न्यूनो वर्तते तदेव उक्तं तत्र कालक्षेपो न कर्तव्यः क्षीणमायुर्दिने दिने यमस्य करुणा नास्ति कर्तव्यो धर्मसंग्रहः इति एकं पद्यं वर्तते। देहः स्नेहविहीन दीपसखयित् आलोच्य पृथ्वीश्वराः अतः एवं रूपेण सर्वे ज्ञात्वा प्राणाञ्जुक्वति न कलामालिं शुद्धाहि युद्धानले अतः ते तावत् एतदेव प्रकृत्या निपातन रूपम् इदं सम्पादयितुं युद्धाग्नौ प्राणान् जुह्वन्ति एतदेव राज्ञः प्रधानो धर्मः भवति राजधर्मः तैः सम्यक् परिपालितः अतः ते अन्य शत्रूणां राज्ञां युद्धं करोति इति दुष्टबुद्ध्या भवान् न वदतु इति वा कथयति। अन्यत् शृणुत इमं चमत्कारं चमत्कारं नाम तेषां किं पश्यतु रक्ते बटे रणमुखे रुधिरेण तस्मिन् रक्ताभवत्यमरोषिदणुव्रतेव सुरेशचेदनुसायक खण्डिताङ्गः साप्युच्चकैः अतनुसायक खण्डितेव एतत् तञ्जावुरी क्षेत्रे विद्यमानानां राज्ञां विषये रक्ते बटे नाम रणम् इत्युक्ते युद्धम् इत्यर्थः रणमुखे युद्ध आरम्भे किं करोति रुधिरेण रक्तेन रक्तेन किं भवन्ति रक्ते रक्ते वर्णे सति तत्र सर्वेश्याः अपि अनुवृताः भवन्ति देवलोकस्त्रियः अपि रणमुखे रुधिरेण रक्ते तस्मिन् बडे अनुवृता इव अमरयोषित् रक्ता भवति नाम युद्ध प्रारम्भे रक्तं यदा रक्तरूपतया वर्तते तद्वत् योद्धा पतिव्रता अङ्गना इव स्वर्गाङ्गनाम् अनुरक्तो भवति स्वर्गाङ्गना नाम यः वीरमरणं प्राप्नोति सः स्वर्गं गच्छति सूरश्चेदनुसायका खण्डिताङ्गः सः पुरुषः बहुभिः बाणैः खण्डितान्यपि सः स्वर्गाङ्गनापि उच्चकैः यदि चेत् साप्युच्चकैः अतनुसायक खण्डितेव तत्र अतनुसायकैः अतनुः इत्युक्ते मन्मथः इत्यर्थः मन्मथबाणैः मन्मथस्य बाणैः खण्डितो भवति नाम मन्मथबाणमपि तं किमपि कर्तुं न शक्नोति नाम सर्वदा युद्धपरायणाः भवितुमर्हन्ति इति अस्मिन् श्लोके उक्तमस्ति अनन्तरं तु श्वः पश्यामः। धन्यवादः।